परिष्कुर्वानात्मा पशुपतिकपर्दं चरणराट् परा परभणितीनां च मुकुटं भवाक्षे पाधोदौ परिहरतु कामाक्षि ममता पराधीनत्वं मे परिमुषत पाधोजमहिमा प्रसूनैः सम्पर्कादमरतरुणी कुन्तलभवैः अभीष्टानां दानादनि समपि कामाक्षी नमतां स्वसङ्गात्कङ्केलीप्रसवजनकत्वेन च शिवे त्रिधा दत्ते वार्तां सुरभिरितिपादो गिरिसुते महामोहस्तेन व्यतिकरभयत्पालयति यो विनिक्षिप्तम् स्वस्मिन्निजजनमनोरत्नमनिशं सरागासोद्रेकात् सततमपि कामाक्षीतरसा किमेवं पादोऽशोकिसलयरुचिं चोरयति ते सदा स्वादुंकारं विषलहरीशालिकणिकां समास्वाद्याश्रान्तं हृदयसुखपोतं जननि मे कृपाजाले फाले क्षणमहिषी कामाक्षीरभसात् गृहीत्वा रुन्दिद्धारस्तव पदयुगी पञ्जरपुटे कलावती कलाभृतो मुकुटसीम्नी लीलावती सृहावती माहेश्वरी भुवनमोहने भास्वती प्रभावती रमे सदा महितरूपसोभावती त्वरावती परे सतां गुरुकृपाम्बुधारावती त्वमैव जगदम्बया भुवनमण्डलं सूयते त्वमैव करुणार्दया तदपि रक्षणं नीयते त्वमैव करकोपय नयनपावके हूयते त्वमैव किल नित्यय जगति सन्ततं सीयते चिराचरजगन्मयीं सकलहृन्मयीं चिन्मयीं गुणत्रयमयीं जगत्त्रयमयीं त्रिधामामयीं परापरमयीं सदा दशदिशां निसाहर्मयीं परां सततसन्मयीं मनसि चिन्मयीं शीलये जय जगदम्बिके हरकुटुम्बिनी वक्त्ररुच जितशरदम्बुजे घनविडम्बिनी केसरु च परमवलम्बनं कुरु सदा पररूपधरे मम गतसंविदो जिरिमडम्बरताण्डविनः भुवनजननी भूषभूतचन्द्रे नमस्ते कलुषशमनि कम्पातीरगेहे नमस्ते निखिलनिगमवेद्ये नित्यरूपे नमस्ते परमशिवमयी पास्यच्छेदहस्ते नमस्ते क्वनत्काञ्ची काञ्चीपुरमणिविपञ्चीलयझ शिरःकम्पा कम्पावसतिरनुकम्पा जलनिधिः घनश्यामा श्यामा कठिनकुचसीमा मनसि मे मृगाक्षी कामाक्षी हरनटनसाक्षी विहरतात् समरविजयकोटी साधकानन्दधाटी मृदुगुणपरिपेटी मुक्षकादम्बवाटी मुनिनुतपरिपाटी मोहिताजाण्डकोटी परमशिववधूटी पातु मां कामकोटी इमं परवरप्रदं प्रकृतिपेसलं पावनं परापरचिदाकृतिप्रकटनप्रदीपायितम् स्तवं पठति नित्यदा मनसि भावयन् अम्बिकां जपेरलमलं मखैरधिकदेहसंशोषणैः इति श्रुतिशतकं सम्पूर्णम्